श्री अन्नपूर्ण अष्टोत्तरशतनामावलिः। ॐ अन्नपूर्णायै नमः। ॐ शिवायै नमः। ॐ देव्यै नमः। ॐ भीमायै नमः। ॐ पुष्ठै नमः। ॐ सरस्वत्यै नमः। ॐ सर्वज्ञै नमः। ॐ पार्वत्यै नमः। ॐ दुर्गायै नमः। ॐ शार्वाण्यै नमः। ॐ शिववल्लभायै नमः। ॐ वेदवेदायै नमः। ॐ महाविद्यायै नमः। ॐ विद्यदात्रै नमः। ॐ विशारदायै नमः। ॐ कुमार्यै नमः। ॐ त्रिपुरायै नमः। ॐ बालायै नमः। ॐ लक्ष्मै नमः। ॐ श्रियै नमः। ॐ भयहारिण्यै नमः। ॐ भावनायै नमः। ॐ विष्णुजनन्यै नमः। ॐ ब्रह्मदिजन्यन्यै नमः। ॐ गणेशजनन्यै नमः। ॐ शक्त्यै नमः। ॐ कुमारजनन्यै नमः। ॐ शुभायै नमः। ॐ भोगप्रदायै नमः। ॐ भगवत्यै नमः। ॐ भक्ताभीष्टप्रदायिन्यै नमः। ॐ भवरोगहरायै नमः। ॐ भावायै नमः। ॐ शुभ्रायै नमः। ॐ परममङ्गलायै नमः। ॐ भावनायै नमः। ॐ चञ्चलायै नमः। ॐ गौर्यै नमः। ॐ चारुचन्द्रकलाधरायै नमः। ॐ विशालाक्षै नमः। ॐ विश्वमात्रे नमः। ॐ विश्ववन्ध्यायै नमः। ॐ विलासिन्यै नमः। ॐ आर्यायै नमः। ॐ कल्याणनिलयायै नमः। ॐ रुद्राण्यै नमः। ॐ कमलासनायै नमः। ॐ शुभप्रदायै नमः। ॐ शुभायै नमः। ॐ अनन्तायै नमः। ॐ मृतपिनापयोधरायै नमः। ॐ अम्बायै नमः। ॐ संहारमथन्यै नमः। ॐ मृडान्यै नमः। ॐ सर्वमङ्गलायै नमः। ॐ विष्णुसंसेवितायै नमः। ॐ सिद्धायै नमः। ॐ ब्राह्मण्यै नमः। ॐ सुरसेवितायै नमः। ॐ परमानन्ददायै नमः। ॐ शान्तायै नमः। ॐ परमानन्दरूपिण्यै नमः। ॐ परमानन्दजनन्यै नमः। ॐ परमानन्दप्रदायिन्यै नमः। ॐ परोपकारनिरातयायै नमः। ॐ परमायै नमः। ॐ भक्तवत्सलायै नमः। ॐ पूर्णचन्द्राभवदान्यै नमः। ॐ पूर्णचन्द्रानिम्बांशुकायै नमः। ॐ शुभलक्षणसम्पन्नायै नमः। ॐ शुभानन्दगुणार्णवायै नमः। ॐ शुभसौभाग्यनिलयायै नमः। ॐ शुभदायै नमः। ॐ रतिप्रियायै नमः। ॐ चण्डिकायै नमः। ॐ चण्डमधन्यै नमः। ॐ चण्डदर्पणनिवारिण्यै नमः। ॐ मार्ताण्डनयनायै नमः। ॐ साध्व्यै नमः। ॐ चन्द्राग्निनयनायै नमः। ॐ सत्त्वै नमः। ॐ पुण्डरीकहरायै नमः। ॐ पूर्णायै नमः। ॐ पुण्यदायै नमः। ॐ पुण्यरूपिण्यै नमः। ॐ। పునీతాయై నమః. ఓం శ్రేష్టమయాయై నమః. ఓం శ్రేష్టధర్మాత్మ వందితాయై నమః. ఓం అసృష్టై నమః. ఓం సంగరహితాయై నమః. ఓం సృష్టిహేతుకవర్ధిన్యై నమః. ఓం వృషారూఢాయై నమః. ఓం శూలహస్తాయై నమః. ఓం స్థితిసంహారకారిణ్యై నమః. ఓం మందస్మితాయై నమః. ఓం స్కందమాత్రే నమః. ఓం శుద్ధచిత్తాయై నమః. ఓం మునిస్తుతాయై నమః. ఓం మహాభగవత్యై నమః. ఓం దక్షాయై నమః. ఓం దక్షద్వార వినాశిన్యై నమః. ఓం సర్వార్థదాత్రై నమః. ఓం సావిత్రై నమః. ఓం సదాశివకుటుంబిన్యై నమః. ఓం నిత్యసుందర సర్వాంగ్యై నమః. ఓం సచ్చిదానందలక్షణాయై నమః. ఓం సర్వదేవతా సంపూజ్యై నమః. ఓం శంకరప్రియవల్లభాయై నమః. ఓం సర్వాధారాయై నమః. ఓం మహాసాధ్వై నమః. ఓం శ్రీ అన్నపూర్ణాయై నమః. ఇతి శ్రీ అన్నపూర్ణ అష్టోత్తర శతనామావళిః.